हर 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 नमः सोमाय च रुद्राय च नमस्तां राज च अरुणाय च नमः शृंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च नीयसे च नमो वृक्षेभ्यो अरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेच्छाय च गोल्याय नमः पार्याय च भार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च लाध्याय च नमः शुष्काय च पेन्याय नमः स्कत्याय च प्रवाह्याय च नमः हिरण्याय च प्रभत्याय च नमः किगोंशलाय च क्षयनाय च नमः खवर्तिने च बलस्तय च नमः गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेष्याय च नमः खाट्याय च गोहरेष्ठाय च नमो हृदयाय च रवेश्वाय च हर हर शंभो शंभो शिव महादेवा शंभो शंभो शिव हर हर